सरस्वती नृत्यतु वाचि मे सदा स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। सप्तमकक्षायाः त्रयोदशः पाठः अमृतं संस्कृतम् इति पाठं पठन्तः स्मः। विश्वस्य उपलब्धासु भाषासु संस्कृतभाषा प्राचीनतमा भाषा अस्ति। भाषेयम् अनेकेषां भाषाणां जननी मता। प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षितः। संस्कृतस्य महत्त्वविषये केनापि कथितं भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। इयं भाषा अतीव वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा। अस्याः वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धमस्ति। कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमम्। कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धमस्ति। गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभटः अकरोत्। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम्। संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं, रसायनशास्त्रं, खगोलविज्ञानं, ज्योतिषशास्त्रं, विमानशास्त्रञ्च इत्यादीनि उल्लेखनीयानि। संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति। यथा सत्यमेव जयते, वसुधैव कुटुम्बकं, विद्ययामृतमश्नुते, योगः कर्मसु कौशलम् इत्यादयः। सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति. Until this we have studied. Further we will study today. केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते। एषा धारणा समीचीना नास्ति। संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति। महापुरुषाणां मतिः, उत्तमजनानां धृतिः, सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति। अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्। येन तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्। केचन कथयन्ति, some people say yet that संस्कृतभाषायां, in the Sanskrit language, केवलं only dharmikam, religious sahityam, literature vartate. Some is there. Some people say that in Sanskrit, what do you say? Om Om. That means people say that only religious text is there in the Sanskrit. That means people are so much ignorant. Those who did not study Sanskrit, they say that Sanskrit means what? Only the religious text. Esha dharana samichina nasti. This opinion is not good because you have not seen. That's why you are telling like that. Is it? So, like that, Samskrita Granthesh, one who doesn't know about it, he will tell like that. Is it not? One who doesn't know about it, he will tell. What is that? It is not of so use. Is it? Samskrita Grantheshu Manava Jivanaya Vividhaha Vishayaha Samavishtaha Santi. In the Sanskrit texts, you can find many topics which will turn your life. So, if you want to upgrade your life, you have so much text in Sanskrit. Just like Mahapurushanam Matihi, the intellectual capacity of the great people, Matihi, Buddhihi,
the intellectual capacity of great people. Uttama jananam dhrutihi, dhrutihi dharana, the beholding of the good people. Samanya jananam jivana paddhati. Even you will find an ordinary person's lifestyles also very well explained in Sanskrit. If you want to see the king's life, it is explained in Sanskrit. If you want to see a labor's life, it is also explained. That means from ordinary person to the superior person to the greatest personalities of the society, everything is explained in Sanskrit. अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्. So we have to study Sanskrit perfectly. तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्. By studying Sanskrit, one can transform himself to a better civilization. So, by transforming yourself as a better citizen, you can transform the society. You can transform yourself, you can transform the society too. Manushasya samajasya cha parishkaraha bhavet. You can change yourself, you can change the society by studying Sanskrit. Let us see grammar points in this slide. Kechana, some people, Kathayanti, tell yat संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते. एषा धारणा समीचीना नास्ति. समीचीनं नाम उत्तमम्. संस्कृतग्रन्थेषु, ग्रन्थः नाम पुस्तकं, मानवजीवनाय, मानवः इत्यस्य पर्यायपदं मनुष्यः, मानवः, मर्त्यः, मनुजः इत्यादीनि पर्यायपदानि सन्ति. समाविष्टाः, सम् अधिकम् आविष्टाः, समाविष्टाः संयोगः अस्ति. मतिः, मतिः नाम बुद्धिः, धृतिः नाम धारणा, जीवनपद्धतिः वर्णिताः सन्ति. अतः अस्माभिः संस्कृतम् अवश्यमेव, अवश्यम् अधिकम् एव, अवश्यमेव संयोगः, तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्. अग्रे पठामः. उक्तञ्च अमृतं संस्कृतं मित्र, सरसं सरलं वचः, भाषासु महनीयं यत् ज्ञान विज्ञान पोषकम्. अमृतं संस्कृतं मित्र, हे मित्र, हे सुहृत्, संस्कृतम amrutam. My dear friend, Sanskrit is like a nectar. Sarasam, very enjoyable. Saralam, very simple. Vachaha, words are there. Very simple words are there. Very enjoyable words are there. Is it not? You will get very positive vibrations by studying the Sanskrit. Bhashasu mahaniyam yat. Among all the language, the greatest language, because it is made very scientific language. Gnana Vijnana Poshakam. It enriches your knowledge, it enriches your scientific approach. That's why people say that Vijnanam, Vijnanam Yagnam Tanute. The Sanskrit itself tells that you should be very scientific. You should be very scientific. You should not be simply closing your eyes and following others. Vijnanam, Vishishtam Gnanam, Vijnanam iti vadama. So that's why all the ancient science is very much explained in Sanskrit. The ancient people were very scientific. They were not following everything. That's why they could measure the distance of all the planets without telescopes.
Is it not something great? They could get the operations, surgeries done. It is written in Sanskrit texts. Is it not great? That's why, if you want to improve your scientific approach, if you want to enhance your knowledge, you must study Sanskrit. We must feel proud that we are in India. If you want to know the real India, please know about the greatness of the Sanskrit. So, my dear students, I have made a PPT for sixth class about the introducing of the Sanskrit. There it is in English. So after completing this lesson, before starting one day, I will put that video. Please see and enhance your knowledge and enjoy and feel proud that you are studying such a great language. Once again, we will read the lesson, complete lesson. त्रयोदशः पाठः अमृतं संस्कृतम्। विश्वस्य उपलब्धासु भाषासु संस्कृतभाषा प्राचीनतमा भाषास्ति। भाषेयम् अनेकेषां भाषाणां जननी मता। प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षितः। संस्कृतस्य महत्त्वविषये केनापि कथितं भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। इयं भाषा अतीव वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव सङ्गणकस्य कृते सर्वोत्तमा भाषा। अस्याः वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धमस्ति। कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमं। कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धमस्ति। गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभटः अकरोत्। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम्। संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं, रसायनशास्त्रं, खगोलविज्ञानं, ज्योतिषशास्त्रं, विमानशास्त्रम् इत्यादीनि उल्लेखनीयानि। संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति। यथा सत्यमेव जयते, वसुधैव कुटुम्बकं, विद्ययामृतमश्नुते, योगः कर्मसु कौशलम् इत्यादयः। सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति। केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते। एषा धारणा समीचीना नास्ति। संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति। महापुरुषाणां मतिः, उत्तमजनानां धृतिः, सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति। अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्। तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्। उक्तञ्च अमृतं संस्कृतं मित्र, सरसं सरलं वचः, भाषासु महनीयं यत् ज्ञानविज्ञानपोषकम्। अमृतं संस्कृतं मित्र, सरसं सरलं वचः, भाषासु महनीयं यत् ज्ञानविज्ञानपोषकम्। ज्ञानविज्ञानपोषकम्। धन्यवादाः। भवतु शुभदिनं, भवतु